अथ षष्ठोऽध्यायः। श्रीशुक उवाच एवं स्तुतः सुरगणैर्भगवान् हरिरीश्वरः तेषामाविर्भूद्राजन् सहस्रार्कोदयद्युतिः तेनैव महसा सर्वे देवाः प्रतिहते क्षणाः न पश्यन् खं दिशः क्षोणीमात्मानं च कुतो विभुं विरिञ्चो भगवान् दृष्ट्वा सह शर्वेण तां तनुं स्वच्छां मरकतश्यामां कञ्जगर्भारुणेक्षणां तप्तहेमावदातेन लसत्कौशेयवाससा प्रसन्नचारु सर्वाङ्गीं सुमुखीं सुन्दरभ्रुवं महामणिकिरीटेन केयूराभ्यां च भूषितां कर्णाभरणनिर्भातकपोलश्रीमुखाम्बुजां काञ्चीकलापवलयहारनूपुरशोभितां कौस्तुभाभरणां लक्ष्मीं बिभ्रतीं वनमालिनीं सुदर्शनादिभिः स्वास्त्रैर्मूर्तिमद्भिरुपासितां तुष्टावदेव प्रवरः सशर्वः पुरुषं परं सर्वामरगणैः साकं सर्वाङ्गैरवनीं गतैः। ब्रह्मोवाच अजातजन्मस्थितिसंयमाय गुणाय निर्वाणसुखार्णवाय अणोरणिम्ने परिगण्यधाम्ने महानुभावाय नमो नमस्ते। रूपं तवैतत्पुरुषर्षभेज्यं श्रेयोऽर्थिभिर्वैदिकतान्त्रिकेण योगेन धातः सहनस्त्रिलोकान् पश्याम्यमुष्मिन्नुह विश्वमूर्तौ त्वय्यग्र आसीत् त्वयि मध्य आसीत् त्वय्यन्त आसीदिदमात्मतन्त्रे त्वमादिरन्तो जगतोऽस्य मध्यं घटस्य मृत्स्नेव परः परस्मात् त्वं माययात्माश्रयया स्वयेदं निर्माय विश्वं तदनुप्रविष्टः पश्यन्ति युक्ता मनसा मनीषिणो गुणव्यवायेऽप्यगुणं विपश्चितः यथाग्निमेधस्य मृतं च गोषु भुव्यन्नमम्बुद्यमने च वृत्तिं योगैर्मनुष्या अधियन्ति हि त्वां गुणेषु बुद्ध्या कवयो वदन्ति तं त्वां वयं नाथ समुज्जिहानं सरोजनाभाति चिरेप्सितार्थं दृष्ट्वा गता निर्वृतिमद्य सर्वे गजादवार्ता इव गाङ्गमम्भः सत्वं विधत्स्वाखिललोकपाला वयं यदर्थास्तव पादमूलं समागतास्ते बहिरन्तरात्मन् किं वान्यविज्ञाप्यमशेषसाक्षिणः अहं गिरित्रश्च सुरादयो ये दक्षादयोऽग्नेरिव केतवस्ते किं वा विदामेष पृथग्विभाता विधत्स्व शं नो द्विजदेवमन्त्रम्। श्रीशुक उवाच एवं विरिञ्चादिभिरीडितस्तद्विज्ञाय तेषां हृदयं तथैव जगादजीमूतगभीरया गिरा बद्धाञ्जलिन् संवृतसर्वकारकान् एक एवेश्वरस्तस्मिन् सुरकार्ये सुरेश्वरः विहर्तु कामस्तानाः समुद्रोन्मथनादिभिः। श्रीभगवानुवाच हन्तब्रह्मन्नहो शम्भो हे देवा मम भाषितं शृणुतावहिताः सर्वे श्रेयो वस्याद्यथासुराः या तदानवदैतेयैस्तावत् सन्धिर्विधीयतां कालेनानुगृहीतैस्तैर्यावद्वो भव आत्मनः अरयोऽपि हि सन्धेयाः सति कार्यार्थगौरवे अहिमूषकवद्देवा ह्यर्थस्य पदवीं गतैः अमृतोत्पादने यत्नः क्रियतामविलम्बितं यस्य पीतस्य वैजन्तुर्मृत्युग्रस्तोऽमरो भवेत् क्षिप्त्वा क्षीरोदधौ सर्वा वीरुतृणलतौषधीः मन्थानं मन्दरं कृत्वा नेत्रं कृत्वा तु वासुकिं सहायेन मया देवा निर्मन्थध्वमतन्द्रिताः क्लेशभाजो भविष्यन्ति दैत्या यूयं फलग्रहाः यूयं तदनुमोदध्वं यदिच्छन्त्यसुराः सुराः न संरम्भेण सिद्ध्यन्ति सर्वेऽर्थाः सान्त्वया यथा न भेतव्यं कालकूटाद्विषाज्जलधिसम्भवात् लोभः कार्यो न वोजातु रोषः कामस्तु वस्तुषु। श्रीशुक उवाच इति देवान् समादिश्य भगवान् पुरुषोत्तमः तेषामन्तर्दधे राजन् स्वच्छन्दगतिरीश्वरः अथ तस्मै भगवते नमस्कृत्य पितामहः
भवश्च जग्मतुः स्वं स्वं धामोपेयुर्बलिं सुराः दृष्ट्वारीनप्यसंयत्तान् जातक्षोभान् स्वनायकान् न्यषेधद्दैत्यराट्श्लोक्यः सन्धिविग्रहकालवित् ते वैरोचनिमासीनं गुप्तं चासुरयूथपैः श्रिया परमया जुष्टं जिताशेषमुपागमन् महेन्द्रः श्लक्ष्णया वाचा सान्त्वयित्वा महामतिः अभ्यभाषत तत्सर्वं शिक्षितं पुरुषोत्तमात् तदरोचत दैत्यस्य तत्रान्ये सुराधिपाः शम्बरोरिष्टनेमिश्च ये च त्रिपुरवासिनः ततो देवासुराः कृत्वा संविदं कृतसहृदाः उद्यमं परमं चक्रुरमृतार्थे परन्तप ततस्ते मन्दरगिरिमोजसोत्पाट्य दुर्मदाः नदन्त उदधिं निन्युः शक्ताः परिघबाहवः दूरभारोद्वः श्रान्ताः शक्रवैरोचनादयः अपारयन्तस्तं वोढुं विवशा विजहुः पथि निपतन् स गिरिस्तत्र बहूनमरदानवान् चूर्णयामास महता भारेण कनकाचलः तांस्तथा भग्नमनसो भग्नबाहूरुकन्धरान् विघ्नाय भगवांस्तत्र बभूव गरुडध्वजः गिरिपातविनिष्पिष्टान् विलोक्यामरदानवान् ईक्षया जीवयामास निर्जरान् निर्वृणान् यथा गिरिं चारोप्य गरुडे हस्ते नैकेन लीलया आरुह्य प्रययावब्धिं सुरासुरगणैर्वृतः अवरोप्य गिरिं स्कन्धात् सुपर्णः पततां वरः ययौ जलान्त उत्सृज्य हरिणा स विसर्जितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने मन्दराचलानयनं नाम षष्ठोऽध्यायः।